श्री मारुति स्तोत्रम्। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये। बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने। गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते। जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे। यातनानाशनायास्तु नमो मर्कटरूपिणे। यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते। हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने। गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते। जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे। यातनानाशनायास्तु नमो मर्कटरूपिणे। यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते। हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने। गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते। जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे। यातनानाशनायास्तु नमो मर्कटरूपिणे। यक्षराक्षसशार्दूल। सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च। नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु। निमग्नाय महीयसे। आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च। नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे। यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते। हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने। गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे। आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च। नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे। यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते। हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने। गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे। आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च। नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे। यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते। हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने। गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय। नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलोकाय वामगिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभीहृते महाबलाय वीराय चिरञ्जीविन उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बलिनामग्रगण्याय नमः पाहि च मारुते। लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय।